श्रीकृष्ण परब्रह्मणे नमः। ओम श्रीकृष्ण परब्रह्मणे नमः। ओम श्रीकृष्ण परब्रह्मणे नमः। ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता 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 अथ अथ प्रथमोऽध्यायः प्रथमोऽध्यायः अथ अथ प्रथमोऽध्यायः अथ प्रथमोऽध्यायः प्रथमोऽध्यायः अर्जुनविषादयोगः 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 धृतराष्ट्र उवाच धृतराष्ट्र उवाच धृतराष्ट्र उवाच धृतराष्ट्र उवाच धृतराष्ट्र उवाच धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरु समवेतायुत्सवः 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 क्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः धर्मक्षेत्रे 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 कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव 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 सञ्जय किम कुर्वत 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 मामकाः पाण्डवाश्चैव किम कुर्वत सञ्जय मामकाः पाण्डवाश्चैव किम कुर्वत सञ्जय मामकाः पाण्डवाश्चैव किम कुर्वत सञ्जय मामकाः